श्रीमद्भागवत माहात्म्यम् अथ प्रथमोऽध्यायः सच्चिदानन्दरूपाय विश्वोत्पत्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयम् नुमः। यम् प्रव्रजन्तमनुपेतमपेतकृत्यम् द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तर्वोऽभिनेदो तम् सर्वभूतहृदयम् मुनिमानतोऽस्मि। नैमिषेषोतमासेनमभिवाद्यम् महामतिम् कथामृतरसास्वादकुशला शौनको ब्रवीत्। शौनक उवाच अज्ञानद्वान्तविद्वंसकोटिसूर्यसमप्रभा सूताख्याहि कथासारम् मम कर्णरसायनम् भक्तिज्ञानविरागाप्तो विवेको वर्धते महान् मायामोहनिरासश्च वैष्णवे क्रियते कथम् इह घोरे कलो प्रायो जीवश्च सुरतम् गतः क्लेशाक्रान्तस्य तस्यैव शोधने किम् परायणम्। श्रेयसाम् यद्भवच्छ्रेयः पावनानाम् च पावनम् कृष्णप्राप्ते करम् शश्वत्साधनम् तद्वदाधुना चिन्तामणिर्लोकसुखम् सुरद्रुस्वर्गसम्पदम् प्रयच्छति गुरु प्रेतौ वैकुण्ठम् योगि दुर्लभम्। सूत उवाच प्रीतिः शौनकचित्ते ते ह्यतो वच्मि विचार्य च सर्वसिद्धान्तनिष्पन्नम् संसारभयनाशनम् भक्त्योगवर्धनम् यच्च कृष्णसन्तोषहेतुकम् तदहम् तेऽभिधास्यामि सावधानतया शृणु। कालव्यालमुखग्रासत्रासनिर्णाशहेतवे श्रीमद्भागवतम् शास्त्रम् कलौकीरेण भाषितम् एतस्मादपरम् किञ्चिन्मनःशुद्ध्येन विद्यते जन्मान्तरे भवेत् पुण्यम् तदा भागवतम् लभेत्। परीक्षिते कथाम् वक्तुम् सभायाम् संस्थिते शुके सुधाकुम्भम् गृहीत्वैव देवास्तत्र समागमन् शुकम् नत्वा वदन् सर्वे स्वकार्यकुशलासुराः कथा सुधाम् प्रयच्छस्व गृहीत्वैव सुधामिमाम् एवम् विनिमये जाते सुधा राज्ञा प्रपीयताम् प्रपास्यामो वयम् सर्वे श्रीमद्भागवतामृतम् क्व सुधा क्वस्कथा लोके क्व काच क्व मणिर्महान् ब्रह्मरातो विचार्येवम् तदा देवाञ्जहासः अभक्तांस्तांश्च विज्ञाय न ददौ स कथामृतम् श्रीमद्भागवते वार्ता सुराणामपि दुर्लभा राज्ञो मोक्षम् तदा वीक्ष्य पुरा धातापि विस्मितः सत्यलोके तुलाम् बद्ध्वा तोलयत्साधनान्यजः लघुन्यन्यानि जातानि गौरवेण इदम् महत् तदा ऋषिगणा सर्वे विस्मयम् परमम् ययुः। मेनिरे भगवद्रूपम् शास्त्रम् भागवतम् कलौ पठनाच्छ्रवणात् सद्यौ वैकुण्ठः फलदायकम् सप्ताहेन श्रुतम् चेतत् सर्वथा मुक्तिदायकम् सनकाद्य पुरा प्रोक्तम् नारदाय दयापरैः यद्यपि ब्रह्म सम्बन्धात् श्रुतमेतत्सुरर्षिना सप्ताह श्रवणविदे कुमारेस्तस्य भाषितः। शौनक उवाच लोकविग्रहमुक्तस्य नारदस्यास्थिरस्य च विदिश्रवे कुतः प्रीतिः संयोग कुत्र तैः सह। सूत उवाच अत्र ते कीर्तयिष्यामि भक्तियुक्तम् कथानकम् शुकेन मम यत्प्रोक्तम् रहस्यम् विचार्य च एकदा हि विशालायाम् चत्वार ऋषयो मलाः सत्सङ्गार्थम् समायाता ददृशुस्तत्र नारदम् कुमारा ओचुः कथम् ब्रह्मन् दीनमुख कुतश्चिन्तातुरो भवान् त्वरितम् गम्यते कुत्र कुतश्चागमनम् तव इदानीम् शून्यचित्तोऽसि गतवित्तो यथा जनः तवेदम् मुक्तसङ्गस्य नोचितम् वद कारणम्। नारद उवाच अहम् तो पृथिवीम् यातो ज्ञात्वा सर्वोत्तमामिते पुष्करम् च प्रयागम् च काशीम् गोदावरीम् तथा हरिक्षेत्रम् कुरुक्षेत्रम् श्रीरङ्गम् सेतुबन्धनम् एवमादिषु तीर्थेषु भ्रममाण इतस्ततः नापश्यम् कुत्रचिच्छर्म मनः सन्तोषकारकम्
कलेना धर्म मित्रेण धरेयं बाधिताधुना। सत्यम नास्ते तप शौचम दया दानम न विद्यते। उदरम भरिणो जेब वराक कोटिभाषिणः। मंदा सुमंद मतयो मंद भाग्याह्युपद्रुताः। पाखंड निरता संतो विरक्ता सपरिग्रहाः। तरुणे प्रभुता गेहे शालको बुद्धिदायकः। कन्या विक्रयिणो लोभा दंपतीनां च कल्कनम्। आश्रमा यवनैरुद्धा तीर्थाने सरितस्तथा। देवतायतनाद्यत्र दुष्टैर्नष्टानि भूरिशः। न योगी नैव सिद्धो वा न ज्ञानी सत्क्रियो नरः। कलिदा वा नले नाद्य साधनं भस्मतां गतम्। अट्टशूला जनपदा शिवशूला द्विजातयः। कामिन्यः केशशूलिन्यः संभवन्ति कलाभिः। एवम् पश्यन् कलिर्दोषान् पर्यटन् नवनीमहम्। यामुनम् तटमापन्नो यत्र लीला हरेरभूत्। तत्राश्चर्यम् मया दृष्टम् श्रूयताम् तन्मुनीश्वराः। एका तु तरुणी तत्र निषण्णा खिन्नमानसा। वृद्धो द्वौ पतितौ पार्श्वे निःश्वसन्तावचेतनौ। शुश्रूषन्ते प्रबोधन्ते रुदते च तयोः पुरः। दश दिक्षो निरीक्षन्ते रक्षितारम् निजम् वपुः। विज्यमाना शतस्त्रीभिर्बोध्यमाना मुहुर्मुहुः। दृष्ट्वा दूराद्गतः सोऽहम् कौतुकेन तदन्तिकम्। माम् दृष्ट्वा चोत्थिता बाला विह्वला चाब्रवीद्वचः। बालोवाच भो भो साधो क्षणम् तिष्ठ मच्चिन्तामपि नाशय। दर्शनम् तव लोकस्य सर्वथा गहरम् परम्। बहुधा तव वाक्येन दुःख शान्तिर्भविष्यति। यदा भाग्यम् भवेत् भूरि भवतो दर्शनम् तदा। नारद उवाच कासि त्वम् का विमोचेम नाद्यः का पद्मलोचनाः। वद देवे सविस्तारम् स्वस्य दुःखस्य कारणम्। बालोवाच अहम् भक्तिरिति ख्याता इमौ मे तनयो मतौ। ज्ञान वैराग्य नामानौ कालयोगेन जर्जरौ। गङ्गाद्यासरितश्चेम मत्सेवार्थम् समागताः। तथापि न च मे श्रेयः सेवितायः सुरैरपि। इदानीम् शृणु मद्वार्ताम् सच्चित्तस्त्वम् तपोधना। वार्ता मे वितताप्यस्ते ताम् श्रुत्वा सुखमावह। उत्पन्ना द्रविडे साहम् वृद्धिम् कर्णाटके गता। क्वचित् क्वचिन् महाराष्ट्रे गुर्जरे जीर्णताम् गता। तत्र घोरकलिर्योगात् पाखण्डे खण्डिताङ्गका। दुर्बलाहम् चिरम् याता पुत्राभ्याम् सह मन्दताम्। वृन्दावनम् पुनः प्राप्य नवीनैव स्वरूपिणी। जाताहम् युवती सम्यक् पृष्ठरूपा तु साम्प्रतम्। इमौ तु शयितावत्र सुतौ मे क्लिश्यतश्रमात्। इदम् स्थानम् परित्यज्य विदेशम् गम्यते मया। जरठत्वम् समायातौ तेन दुःखेन दुःखिता। साहम् तु तरुणी कस्मात् सुतो वृद्धा विमौ कुतः। त्रयाणाम् सहचारित्वात् वैपरित्यम् कुतः स्थितम्। घटते जरठा माता तरुणो तनयाबिते। अतः शोचामि चात्मानम् विस्मयाविष्टमानसा। वद योगनिधे धीमन् कारणम् चात्र किम् भवेत्। नारद उवाच ज्ञानेनात्मनि पश्यामि सर्वमेतत् तवानघे। न विषादस्त्वया कार्यो हरिः क्षमते करिष्यते। सूत उवाच क्षणमात्रेण तज्ज्ञात्वा वाक्यमूचे मुनीश्वरः। नारद उवाच शृणुस्वावहिता बाले युगोऽयम् दारुणः कलिः। तेन लुप्तः सदाचारो योगमार्गस्तपंसि च। जना अघासु रायन्ते साठ्यदुष्कर्मकारिणः। इह सन्तो विषेदन्ते प्रहिष्यन्ति ह साधवः। धत्ये धैर्यम् तु यो धीमान् सधीर पण्डितोऽथवा। अस्पृश्यानवलोक्येयम् शेषभारकरीधरा।
वर्षे वर्षे क्रमा जाता मंगलम नापि दृश्यते न त्वामपि सुतै साकम् कोऽपि पश्यति साम्प्रतम् उपेक्षितानुरागान्धैर्जजरत्वेन संस्थिता वृन्दावनस्य संयोगात् पुनस्त्वं तरुणी न वा धन्यम् वृन्दावनम् तेन भक्तिर्नृत्यति यत्र च अत्रैमो ग्राहकाभावात् न जरामपि मुञ्चतः किञ्चिदात्मसुखे नेह प्रसुप्तिर्मन्यते नयोः भक्तिरुवाच कथम् परीक्षिता राज्ञा स्थापितो यश्चुचेक्कलिः प्रवृत्ते तु कलौ सर्व सारः कुत्र गतो महान् करुणापरेण हरिणाप्य इमम् मे संशयम् छिन्दे त्वद्वाचा सुखितास्म्यहम् नारद उवाच यदि पृष्टस्त्वया बाले प्रेमतः श्रवणम् कुरु सर्वम् वक्ष्यामि ते भद्रे कश्मलम् ते गमिष्यति यदा मुकुन्दो भगवान् क्ष्माम् त्यक्त्वा स्वपदम् गतः तद्दिनात् कलिरायातः सर्वसाधनबाधकः दृष्टो दिग्विजये राज्ञा दीनवच्छरणम् गतः न मया मारणीयोऽयम् सारङ्ग इव सारभुक् यत्फलम् नास्ति तपसा न योगेन समाधिना तत्फलम् लभते सम्यक् कलौ केशवकीर्तनात् एकाकारम् कलिम् दृष्ट्वा सारवत्सारनीरसम् विष्णुरात स्थापितवान् कलिजानाम् सुखाय च कुकर्माचरणात् सारः सर्वतो निर्गतो धुना पदार्था संस्थिता भूमौ बीजहीनास्तु सा यथा विप्रैर्भागवते वार्ता गेहे गेहे जने जने कारिता कणलोभेन कथासारस्ततो गतः अत्युग्रभूरि कर्माणो नास्ति कारौरवा जनाः तेऽपि तिष्ठन्ति तीर्थेषु तीर्थसारस्ततो गतः कामक्रोध महालोभ तृष्णा व्याकुलचेतसः तेऽपि तिष्ठन्ति तपसे तपः सारस्ततो गतः मनसश्चाजयाल्लोभात् दम्भात् पाखण्ड संश्रयात् शास्त्रानभ्यसना चैव ध्यानयोगफलम् गतम् पण्डितास्तु कलत्रेण रमन्ते महिषा इव पुत्रस्योत्पादने दक्षा अदक्षा मुक्तिसाधने न हि वैष्णवता कुत्र सम्प्रदाय पुरःसरा एवम् प्रलयताम् प्राप्तो वस्तु सारस्थले स्थले अयम् तु युगधर्मो हि वर्तते कस्य दूषणम् अतस्तु पुण्डरीकाक्षः सहते निकटे स्थितः सूत उवाच इति तद्वचनम् श्रुत्वा विस्मयम् परमम् गता भक्तिरुचे वचो भूयः श्रूयताम् तच्च शौनका भक्तिरुवाच शुरर्षे त्वम् हि धन्योऽसि मद्भाग्येन समागतः साधूनाम् दर्शनम् लोके सर्वसिद्धिकरम् परम् जयति जगति मायाम् यस्य कायाधवस्ते वचनरचनमेकम् केवलम् चाकलय्य ध्रुवपदमपि यातो यत्कृपातो ध्रुवोऽयम् सकलकुशलपात्रम् ब्रह्मपुत्रम् नतास्मि इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये भक्तिनारदसमागमो नाम प्रथमोऽध्यायः अथ द्वितीयोऽध्यायः भक्ति का दुख दूर करने के लिए नारद जी का उद्योग। नारद उवाच वृथा खेदयसे बाले अहो चिंता तुरा कथम् श्री कृष्ण चरणाम् भोजम् स्मर दुःखम् गमिष्यते द्रौपदी च परित्राता येन कौरव कश्मलात् पालिता गोप सुन्दर्यः स कृष्णः क्वापि नो गतः त्वम् तु भक्ति प्रिया तस्य सततम् प्राणतोऽधिका त्वया होतस्तु भगवान् याति नीच गृहेष्वपि सत्यादित्रि युगे बोध वैराग्यो मुक्तिसाधकौ
कलौ तो केवला भक्ते ब्रह्म सायुज्य कारिणे इति निश्चित्त चिद्रूपः सद्रूपां त्वां ससर्जः परमानन्द चिन्मूर्तिः सुन्दरीं कृष्णवल्लभां बद्वाञ्जलिं त्वया पृष्टं किं करोमीति चैकदा त्वां तदाज्ञापयत् कृष्णो मद्भक्तान् पोषयेति च अङ्गीकृतं त्वया तद्वै प्रसन्नो भूद्धरिस्तथा मुक्तिं दासीं ददौ तुभ्यं ज्ञान वैराग्य का विमौ पोषणं स्वेन रूपेण वैकुंठे त्वं करोषि च भूमो भक्त विपोषाय छाया रूपं त्वया कृतं मुक्तिं ज्ञानं विरक्तिं च सह कृत्वा गता भुवे कृता देद्वापरस्यान्तं महानन्देन संस्थिता कलौ मुक्ते क्षयं प्राप्ता पाखंडामय पीडिता त्वदाज्ञया गता शीघ्रं वैकुंठं पुनरेवसा स्मृता त्वयापि चात्रैव मुक्तिरायाति याति च पुत्रे कृत्य त्वये मौ च पार्श्वे स्वस्यैव रक्षितौ उपेक्षात कलौ मन्दौ वृद्धौ जातौ सुतौ तव तथापि चिन्तां मुञ्च त्वमुपायं चिन्तयाम्यहम् कलिना सदृशः कोपे युगो नास्ति वरानने तस्मिस्त्वां स्थापयिष्यामि गेहे गेहे जने जने अन्यधर्मास्तिरस्कृत्य पुरस्कृत्य महोत्सवान् तदा नाहं हरिर्दासो लोके त्वां न प्रवर्तये त्वदविन्ताश्च ये जीवा भविष्यन्ति कलाविह पापिनोऽपि गमिष्यन्ति निर्भयं कृष्णमन्दिरम् येषां चित्ते वसेद् भक्तिः सर्वदा प्रेमरूपिणी न ते पश्यन्ति कीनाशं स्वप्नेऽप्यमलमूर्तयः न प्रेतो न पिशाचो वा न राक्षसो वासुरोऽपि वा भक्तियोक्ता मनस्कानां स्पर्शनेन प्रभुर्भवेत् न तपोभिर्न वेदैश्च न ज्ञानेनापि कर्मणा हरिर्हि साध्यते भक्त्या प्रमाणं तत्र गोपिकाः नृणां जन्म सहस्रेण भक्तौ प्रेतिर्हि जायते कलौ भक्तिः भक्त्या कृष्णः पुरस्थितः भक्तिद्रोहकराये च ते सेदन्ति जगत्त्रये दुर्वासा दुःखमापन्नः पुरा भक्तविनिन्दकः अलं व्रतैरलं तीर्थैरलं योगैरलं मखैः अलं ज्ञानकथालापै भक्तिरेकैव मुक्तिदा सूत उवाच इति नारद निर्णेतं स्वमाहात्म्यं निशम्यसा सर्वाङ्गपुष्टिसंयुक्ता नारदं वाक्यमब्रवीत् भक्तिरुवाच अहो नारद धन्योऽसि प्रेतिस्ते मयि निश्चला न कदाचिद् विमुञ्चामि चित्ते स्थास्यामि सर्वदा कृपालुना त्वया साधो मद्बाधाध्वंसिताक्षणात् पुत्रयोश्चेतना नास्ते ततो बोधय बोधय सूत उवाच तस्या वच समाकर्ण्य कारुण्यम् नारदो गतः तयोर्बोधनमारेभे कराग्रेण विमर्दयन् मुखम संयोज्य कर्णान्ते शब्दमुच्चै समुच्चरन् ज्ञान प्रबुध्यताम् शीघ्रम् रे वैराग्य प्रबुध्यताम् वेद वेदान्त घोषैश्च गीता पाठैर्मुहुर्मुहुः बोध्यमानौ तदा तेन कथम चिच्चोत्थितौ बलात् नेत्रैरनवलोकन्तौ जृम्भन्तौ सालसावुभौ बकवत्पलितौ प्रायः शुष्ककाष्ठसमाङ्गकौ छुच्छामौ तौ निरीक्ष्यैव पुनम् स्वापपरायणौ ऋषिश्चिन्तापरो जातः किं विधेयम् मयेति च अहो निद्रा कथम् याते वृद्धत्वम् च महत्तरम् चिन्तयन्निति गोविन्दम् स्मारयामास भार्गव व्योमबाणे तदैवाभून् मार्षे खिद्यतामिति
उद्यम सफलस्तेयम् भविष्यति न संशयः। एतदर्थं तु सत्कर्म सुरर्षे त्वं समाचर। तत्ते कर्माभिधास्यन्ते साधव साधुभूषणाः। सत्कर्मणि कृते तस्मिन् सनिद्रा वृद्धतानयोः। गमिष्यति क्षणाद् भक्तिः सर्वतः प्रसरिष्यति। इत्याकाशवच स्पष्टम् तत्सर्वैरपि विश्रुतम्। नारदो विस्मयम् लेभे नेदम् ज्ञातमिति ब्रुवन्। नारद उवाच अनयाकाशवाण्यापि गोप्यत्वेन निरूपितम्। किं वा तत्साधनम् कार्यम् येन कार्यम् भवेत्तयोः। क्व भविष्यन्ति सन्तस्ते कथम् दास्यन्ति साधनम्। मयात्र किम् प्रकर्तव्यम् यदुक्तम् व्योम भाषया। सूत उवाच तत्र द्वावपि संस्थाप्य निर्गतो नारदो मुनिः। तीर्थम् तीर्थम् विनिष्क्रम्य पृच्छन् मार्गे मुनीश्वरान्। वृतान्त श्रूयते सर्वै किञ्चिन्निश्चित्यनोच्यते। असाध्यम् केचन प्रोचुः दुर्गेयमिति चापरे। मोके भूतास्तथान्ये तु कियन्तस्तु पलायिताः। हाहाकारो महानासेत् त्रैलोक्ये विस्मयावहः। वेद वेदान्त घोषैश्च गीतापाठैर्विबोधितम्। भक्तिज्ञान विरागाणाम् नोदत्तिष्ठत्रिकम् यदा। उपायो नापरोस्तेते कर्णे कर्णे जपञ्जनाः। योगिना नारदेनापि स्वयम् न ज्ञायते तु यत्। तत् कथम् शक्यते वक्तुम् इतरैरिह मानुषैः। एवम् ऋषिगणे पृष्टये निर्णयोक्तम् दुरासदम्। ततश्चिन्तातुरस्तोथ बदरे वनमागतः। तपश्चरामि चात्रेते तदर्थम् कृतनिश्चयः। तावद्ददर्श पुरतः सनकादीन्मुनीश्वरान्। कोटिसूर्यसमाभासान् उवाच मुनिसत्तमः। नारद उवाच इदानीम् भूरिभाग्येन भवद्भिः सङ्गमो भवत्। कुमार ब्रुवताम् शीघ्रम् कृपाम् कृत्वा ममोपरि। भवन्तो योगिनः सर्वे बुद्धिमन्तो बहुश्रुताः। पञ्चहायन संयुक्ताः पूर्वेषामपि पूर्वजाः। सदा वैकुण्ठनिलया हरिकीर्तन तत्पराः। लीलामृतरसोन्मत्ताः कथा मात्रैकजीविनः। हरिः शरणमेवम् हि नित्यम् येषाम् मुखे वचः। अतः कालसमादिष्टा जरा युष्मान्न बाधते। येषाम् भ्रूभङ्गमात्रेण द्वारपालौ हरे पुरा। भूमौ निपतितौ सद्यौ यत्कृपातः पुरम् गतौ। अहो भाग्यस्य योगेन दर्शनम् भवतामिह। अनुग्रहस्तु कर्तव्यौ मयि देने दयापरैः। अशरीरज्ञिरोक्तम् यत् तत्किम् साधनमुच्यताम्। अनुष्ठेयम् कथम् तावत् प्रब्रुवन्तु सविस्तरम्। भक्तिज्ञान विरागाणाम् सुखमुत्पद्यते कथम्। स्थापनम् सर्ववर्णेषु प्रेमपूर्वम् प्रयत्नतः। कुमारा ऊचुः माम् चिन्ताम् कुरु देवर्षे हर्षम् चित्ते समावह। उपाय सुखसाध्योऽत्र वर्तते पूर्व एव हि। अहो नारद धन्योऽसि विरक्तानाम् शिरोमणिः। सदा श्रीकृष्णदासानाम् अग्रणी योगभास्करः। त्वयि चित्रम् न मन्तव्यम् भक्त्यर्थमनुवर्तिनि। घटते कृष्णदासस्य भक्तेः संस्थापना सदा। ऋषिभिर्बहवो लोके पन्था नः प्रकटीकृताः। श्रमसाध्याश्च ते सर्वे प्रायः स्वर्गफलाप्रदाः। वैकुण्ठसाधकः पन्थाः स तु गोप्यो हि वर्तते। तस्योपदेष्टा पुरुषः प्रायो भाग्येन लभ्यते।
सत्कर्म तव निर्दिष्टम् व्योम वाचा तु यत्पुरा तदुच्यते शृणुस्वाद्य स्थिर चित्त प्रसन्नधेः द्रव्य यज्ञास्तपो यज्ञ योग यज्ञास्तथा परे स्वाध्याय ज्ञान यज्ञाश्च ते तु कर्म विसूचकाः सत्कर्म सूचको नूनम् ज्ञान यज्ञ स्मृतो बुधैः श्रीमद्भागवतालापः सतु गीतम शुकादिभिः भक्ति ज्ञान विरागाणाम् तदघोषेण बलम् महत् व्रजिष्यति द्वयो कष्टम् सुखम् भक्तिर्भविष्यति प्रलयम् हि गमिष्यन्ते श्रीमद्भागवतध्वनेः कलिर्दोषा इमे सर्वे सिंह शब्दात् वृका इव ज्ञान वैराग्य संयुक्ता भक्तिः प्रेम रसा वहा प्रतिगेहम् प्रतिजनम् ततः क्रीडाम् करिष्यते नारद उवाच वेद वेदांत घोषेश्च गीता पाठै प्रबोधितम् भक्ति ज्ञान विरागाणाम् नोदत्तिष्ठत्रिकम् यदा श्रीमद्भागवतालापात् कथम् बोधमिष्यते तत्कथासुक वेदार्थः श्लोके श्लोके पदे पदे छिन्दन्तु संशयम् येनम् भवन्तो मोघदर्शनाः विलम्बो नात्र कर्तव्य शरणागत वत्सलाः कुमारा ऊचुः वेदोपनिषदाम् सारात् जाता भागवते कथा अत्युत्तमा ततो भाते पृथक् भूता फलाकृते आमूलाग्रम् रसः तिष्ठन् आस्ते न स्वाद्यते यथा स भूय सम्पृथग् भूतः फले विश्वमनोहरः यथा दुग्धे स्थितम् सर्पिः न स्वादायोपकल्पते पृथग् भूतम् हि तद्गव्यम् देवानाम् रसवर्धनम् इक्षुणामपि मध्यान्तम् शर्करा व्याप्यतिष्ठते पृथग् भूता च सामिष्टा तथा भागवते कथा इदम् भागवतम् नाम पुराणम् ब्रह्म सम्मितम् भक्ति ज्ञान विरागाणाम् स्थापनाय प्रकाशितम् वेदांत वेद सुस्नाते गीताया अपि कर्तरे परितापवते व्यासे मुह्यत्य ज्ञान सागरे तदा त्वया पुरा प्रोक्तम् चतुश्लोक समन्वितम् तदेय श्रवणात् सद्यो निर्बाधो बादरायणः तत्र ते विस्मयः केन यतः प्रश्नकरो भवान् श्रीमद्भागवतम् श्राव्यम् शोक दुःख विनाशनम् नारद उवाच यद्दर्शनम् च विनिहन्त्य शुभानि सद्यः श्रेयस्तनोति भव दुःख दवार्दितानाम् निःशेष शेष मुख गीत कथय कपानाः प्रेम प्रकाश कृतये शरणम् गतोऽस्मि भाग्योदयेन बहुजन्म समार्जितेन सत्संगमम् च लभते पुरुषो यदा वै अज्ञान हेतु कृत मोह मदांधकार नाशं विधाय हि तदोदयते विवेकः इति श्री पद्म पुराणे उत्तरखंडे श्रीमद्भागवत माहात्म्ये कुमार नारद संवादो नाम द्वितीयोऽध्यायः अथ तृतीयोऽध्यायः भक्ति के कष्ट की निवृत्ति। नारद उवाच ज्ञान यज्ञम् करिष्यामि शुकशास्त्र कथोज्ज्वलम् भक्ति ज्ञान विरागाणाम् स्थापनार्थम् प्रयत्नतः कुत्र कार्यो मया यज्ञः स्थलम् तद्वाच्यतामिह महिमा शुकशास्त्रस्य वक्तव्यो वेदपारगैः क्रियद्भिर्दिविषै श्राव्या श्रीमद्भागवते कथा को विधिस्तत्र कर्तव्यो ममेदम् ब्रुवतामितः कुमारा ऊचुः शृणु नारद वक्ष्यामो विनम्राय विवेकिने गङ्गाद्वार समीपे तु तटमानन्दनामकम् नाना ऋषिगणैर्जुष्टम् देवसिद्धनिषेवितम् नाना तरुलता किरणम्
नवकोमलवालुकम् रम्यमेकान्तदेशस्थम् हेमपद्मसुसौरभम् यत्समेपस्थजीवानाम् वैरम् चेतसि न स्थितम् ज्ञानयज्ञस्त्वया तत्र कर्तव्यो ह्यप्रयत्नतः अपूर्वरसरूपा च कथा तत्र भविष्यति पुरस्थम् निर्बलम् चैव जराजीर्णकलेबरम् तद्वयम् च पुरस्कृत्य भक्तिस्तत्रागमिष्यति यत्र भागवती वार्ता तत्र भक्त्यादिकम् व्रजेत् कथाशब्दम् समाकर्ण्य तत्रिकम् तरुणायते सूत उवाच एवमुक्त्वा कुमारास्ते नारदेन समम् ततः गङ्गातटम् समाजग्मु कथापानाय सत्वराः यदा यातास्तटम् ते तु तदा कोलाहलोऽप्यभूत् भूर्लोके देवलोके च ब्रह्मलोके तथैव च श्रीभागवत पेयोष पानाय रसलम् पटाः धावन्तोऽप्याययौ सर्वे प्रथमम् ये च वैष्णवाः भृगुर्वसिष्ठश्च वनश्च गौतमो मेधातिथिर्देवलदेवरातौ रामस्तथा गादिसुतश्च शाकलो मृकण्डपुत्रा त्रिजपिप्पलादाः योगेश्वरो व्यासपराशरौ च छायाशुको जाजलिजह्नुमुख्याः सर्वेऽप्यमी मुनिगणा सह पुत्रशिष्याः स्वस्त्रेभिराययोर्नतिप्रणयेन युक्ताः वेदान्तानि च वेदाश्च मन्त्रास्तन्त्रास्मूर्तयः दश सप्त पुराणानि षट् शास्त्राणि तथा ययोः गङ्गाद्या सरितस्तत्र पुष्करादिः सरांसि च क्षेत्राणि च दिश सर्वा दण्डकादिवनानि च नगादयो ययोस्तत्र देवगन्धर्वदानवाः गुरुत्वा तत्र नायातान् भृगो सम्बोध्य चानयत् दीक्षिता नारदेनाथ दत्तमासनमुत्तमम् कुमारा वन्दिता सर्वै निषेधो कृष्ण तत्पराः वैष्णवाश्च विरक्ताश्च न्यासिनो ब्रह्मचारिणः मुखभागे स्थितास्ते च तदग्रे नारदस्थितः एकभागे ऋषिगणा तदन्यत्र दिवौकसः वेदोपनिषदोऽन्यत्र तीर्थान्यत्र स्त्रियोऽन्यतः जय शब्दो नमः शब्दः शङ्खशब्दस्तथैव च चूर्णलाजा प्रसूनानाम् निक्षेप सुमहानभूत् विमानानि समारुह्यः कियन्तो देवनायकाः कल्पवृक्ष प्रसूनैस्तान् सर्वांस्तत्र समाकिरन् सूत उवाच एवम् तेष्वेकचित्तेषु श्रीमद्भागवतस्य च माहात्म्यमुचिरे स्पष्टम् नारदाय महात्मने कुमारा ओचुः अथ ते वर्ण्यते स्माभिः महिमा शुकशास्त्रजः यस्य श्रवणमात्रेण मुक्तिः करतले स्थिता सदासेव्या सदासेव्या श्रीमद्भागवते कथा यस्या श्रवणमात्रेण हरिश्चित्तम् समाश्रयेत् ग्रन्थोऽष्टादशसाहस्रो द्वादशस्कन्दसंमितः परिक्षेक्षुकसंवादः शृणु भागवतम् च तत् तावत् संसारचक्रेऽस्मिन् भ्रमते ज्ञानतः पुमान् यावत् कर्णगता नास्ति शुकशास्त्रकथाक्षणम् किम् श्रुतेर्बहुभिः शास्त्रैः पुराणैश्च भ्रमावहैः एकम् भागवतम् शास्त्रम् मुक्तिदानेन गर्जते कथा भागवतस्यापि नित्यम् भवति यद्गृहे तद्गृहम् तीर्थरूपम् हि वसताम् पापनाशनम् अश्वमेधसहस्राणि वाजपेयशतानि च शुकशास्त्रकथायाश्च कलाम् नार्हन्ति षोडशीम्
तावत् पापानि देहेस्मिन् निवसन्ति तपोधनाः यावन्न श्रूयते सम्यक् श्रीमद्भागवतम् नरैः न गंगा न गयाकाशे पुष्करम् न प्रयागकम् शुकशास्त्रकथायाश्च फलेन समतां नयेत् श्लोकार्धम् श्लोकपादम् वा नित्यम् भागवतोद्भवम् पठस्व स्वमुखेनैव यदिच्छसि पराम् गतिम् वेदादिर्वेदमाता च पौरुषम् सूक्तमेव च त्रये भागवतम् चैव द्वादशाक्षर एव च द्वादशात्मा प्रयागश्च कालः संवत्सरात्मकः ब्राह्मणाश्चाग्निहोत्रम् च सुरभिर्द्वादशे तथा तुलसे च वसन्तश्च पुरुषोत्तम एव च एतेषाम् तत्त्वतः प्राज्ञैः न पृथक् भाव इष्यते यश्च भागवतम् शास्त्रम् वाचहेदर्थतो निशम् जन्मकोटिकृतम् पापम् नश्यते नात्र संशयः श्लोकार्धम् श्लोकपादम् वा पठेद्भागवतम् च यः नित्यम् पुण्यमवाप्नोति राजसूयाश्वमेधयोः उक्तम् भागवतम् नित्यम् कृतम् च हरिचिन्तनम् तुलसी पोषणम् चैव धेनूनाम् सेवनम् समम् अन्तकाले तु येनैव श्रूयते शुकशास्त्रवाक् प्रीत्या तस्यैव वैकुण्ठम् गोविन्दोऽपि प्रयच्छते हेमसिंहयुतम् चेतद् वैष्णवाय ददाति च कृष्णेन सह सायुज्यम् सपुमान् लभते ध्रुवम् आजन्म मात्रमपि येन शठेन किञ्चित् चित्तम् विधाय शुकशास्त्रकथा न पीता चाण्डालवच्च खर्वत् वततेन नीतम् मिथ्या स्वजन्म जननी जनि दुःखभाजा जीवच्छवो निगदितस्ततु पापकर्मा येन श्रुतम् शुककथा वचनम् न किञ्चित् धिक्तम् नरम् पशुसमम् भुविभाररूपम् एवम् वदन्ति दिवि देव समाजमुख्याः दुर्लभैव कथा लोके श्रीमद्भागवतोद्भवा कोटिजन्म समुत्थेन पुण्येनैव तु लभ्यते तेन योगनिधे धीमन् श्रोतव्यासा प्रयत्नतः दिनानाम् नियमो नास्ति सर्वदा श्रवणम् मतम् सत्येन ब्रह्मचार्येण सर्वदा श्रवणम् मतम् अशक्यत्वाकलो बोध्यौ विशेषोत्र शुकाज्ञया मनोवृत्तिजयश्चैव नियमाचरणम् तथा दीक्षा कर्तुमशक्यत्वात् सप्ताहश्रवणम् मतम् श्रद्धातः श्रवणे नित्यम् माघे तावद्धि यत्फलम् तत्फलम् शुकदेवेन सप्ताहश्रवणे कृतम् मनसश्चाजयाद्रोगात् पुंसाम् चैवायुषक्षयात् कलिर्दोषबहुत्वाच्च सप्ताहश्रवणम् मतम् यत्फलम् नास्ति तपसा न योगेन समाधिना अनायासेन तत्सर्वम् सप्ताहश्रवणे लभेत् यज्ञात् गर्जति सप्ताहः सप्ताहो गर्जति व्रतात् तपसो गर्जते प्रोच्चै तीर्था नित्यम् हि गर्जति योगात् गर्जति सप्ताहो ध्यानात् ज्ञानाच्च गर्जते किम् ब्रूमो गर्जनम् तस्य रे गर्जति गर्जति शौनक उवाच साश्चर्यमेतत् कथितम् कथानकम् ज्ञानादिधर्मान् विगणय्य साम्प्रतम् निःश्रेयसे भागवतम् पुराणम् जातम् कुतो योगविदादिसूचकम् सूत उवाच यदा कृष्णो धराम् त्यक्त्वा स्वपदम् गन्तुमुद्यतः एकादशम् परिश्रुत्यात् युद्धवो वाक्यमब्रवेत् उद्धव उवाच त्वम् तु यास्यसि गोविन्द भक्तकार्यम् विधाय च मच्चित्ते महते चिन्ता ताम् श्रुत्वा सुखमावह
आगतो यम कलिर्घोरौ भविष्यन्ति पुनः खलाः तत्संगे नैव संतोपे गमिष्यन्त्युग्रतां यदा तदा भारवती भूमिः गोरूपे यमकमाश्रयेत् अन्यो न दृश्यते त्राता त्वत्तः कमललोचना अतः सत्सुदयां कृत्वा भक्तवत्सलमाव्रज भक्तार्थं सगुणो जातो निराकारोऽपि चिन्मयः त्वद्वियोगेन ते भक्ताः कथं स्थास्यन्ते भूतले निर्गुणोपासने कष्टम् अतः किञ्चिद् विचारय इत्युद्धव वचः श्रुत्वा प्रभासे चिन्तयत् हरिः भक्तावलम्बनार्थाय किं विधेयमयेति च स्वकीयं यद्भवेत् तेजः तच्च भागवते दधात् तिरोधाय प्रविष्टोऽयं श्रीमद्भागवतार्णवम् तेनेयं वाङ्मयी मूर्तिः प्रत्यक्षा वर्तते हरेः सेवनाश्रवणात् पाठात् दर्शनात् पापनाशिनी सप्ताह श्रवणं तेन सर्वेभ्योऽप्यधिकं कृतं साधनानि तिरस्कृत्य कलौ धर्मोऽयमीरितः दुःखदारिद्र्यदौर्भाग्य पापप्रक्षालनाय च कामक्रोधजयार्थं हि कलौ धर्मोऽयमीरितः अन्यथा वैष्णवी माया देवैरपि सुदुस्त्यजा कथं त्याज्या भवेत् पुंभिः सप्ताहोतः प्रकीर्तितः सूत उवाच एवं नगाः श्रवणोर्धर्मे प्रकाश्यमाने ऋषिभि सभायाम् आश्चर्यमेकं समभूत्तदानीम् तदुच्यते संसृणु शौनकत्वम् भक्तिः सुतौ तौ तरुणो गृहीत्वा प्रेमैकरूपा सहसा विरासीत् श्रीकृष्ण गोविन्द हरे मुरारे नाथेति नामानि मुहुर्वदन्ति तां चागतां भागवतार्थभूषां सुचारुवेषां ददृशो सदस्याः कथं प्रविष्टा कथमागतेयम् मध्ये मुनीनामिति तर्कयन्तः ओचुः कुमारा वचनं तदानीं कथार्थतो निष्पतिता धनेयम् एवं गिरसा ससुता निशम्य सनत्कुमारं निजगादनम्रा भक्तिरुवाच भवद्भिरद्येव कृतास्मि पुष्टा कलिप्रणष्टापि कथारसेन क्वाहं तु तिष्ठाम्यधुना ब्रुवन्तो ब्रह्मा इदं तां गिरिमुचिरेते भक्तेषु गोविन्दस्वरूपकर्त्री प्रेमैकधर्त्री भवरोगहन्त्री सा त्वं च तिष्ठस्व सुधैर्यसंश्रया निरन्तरं वैष्णवमानसानि ततोऽपि दोषा कलिजा इमे त्वां द्रष्टुं न शक्ता प्रभवोऽपि लोके एवं तदाज्ञावसरेऽपि भक्तिः तदा निषण्णा हरिदासचित्ते सकलभुवन मध्ये निर्धनास्तेऽपि धन्या निवसति हृदयेषां श्रीहरिर्भक्तिरेका हरिरपि निजलोकं सर्वथातो विहाय प्रविशति हृदि तेषां भक्तिसूत्रोपनद्धः ब्रूमोद्यत्ते किमधिकं महिमानमेवं ब्रह्मात्मकस्य भुवि भागवताभिधस्य यत्संश्रया निगदिते लभते सुवक्ता श्रोताऽपि कृष्णसमतामलमन्यधर्मैः इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये भक्तिकष्टनिवर्तनम् नाम तृतीयोऽध्यायः अथ चतुर्थो अध्यायः गोकर्णोपाख्यानप्रारम्भ सूत उवाच अथ वैष्णवचित्तेषु दृष्ट्वा भक्तिमलौकिकीम् निजलोकम् परित्यज्य भगवान् भक्तवत्सलः वनमालिघनश्यामः पीतवासा मनोहरः काञ्चे कलापरुचिरौ लसन्मुकुटकुण्डलः
त्रिभंग ललितश्चारुहु कौस्तुभेन विराजितः कोटिमन्मथ लावण्यो हरिचंदन चर्चितः परमानंद चिन्मूर्ते मधुरो मुरलीधरः आविवेश स्वभक्तानां हृदयान्यं मलानि च वैकुंठवासिनो ये च वैष्णवा उद्धवादयः तत्कथा श्रवणार्थं ते गूढ़रूपेण संस्थिताः तदा जय जया रावो रसपुष्टिरलौकिकी चूर्ण प्रसून वृष्टिश्च मुहु शंखरवोप्यभूत् तत्सभा संस्थितानां च देह गेहात्म विस्मृतिः दृष्ट्वा च तन्मयावस्थां नारदो वाक्यमब्रवीत् अलौकिकोऽयं महिमा मुनीश्वरा सप्ताह जन्योऽथ विलोकितो मया मूढ़ाशठा ये पशुपक्षिणोत्र सर्वेऽपि निष्पापतमा भवन्ति अतो नृलोके ननु नास्ति किञ्चित् चित्तस्य शोधाय कलौ पवित्रम् अघोग विध्वंसकरम् तथैव कथा समानम् भुवि नास्ति चान्यत् के विशुध्यन्ति वदन्तु मह्यम् सप्ताह यज्ञेन कथामयेन कृपालुभिर्लोकहितम् विचार्य प्रकाशितः कोऽपि नवीन मार्गः कुमारा ऊचुः ये मानवा पापकृतस्तु सर्वदा सदा दुराचार रता विमार्गगाः क्रोधाग्निदग्धा कुटिलाश्च कामिनः सप्ताह यज्ञेन कलौ पुनन्ति ते सत्येन हीना पितृमातृदोषका तृष्णाकुलाश्चाश्रमधर्मवर्जिताः ये दाम्भिका मत्सरिणोऽपि हिंसकाः सप्ताह यज्ञेन कलौ पुनन्ति ते पञ्चोग्रपापाश्छलछद्मकारिणः क्रूरा पिशाचा इव निर्दयाश्च ये ब्रह्मस्वपुटाव्यभिचारकारिणः सप्ताह यज्ञेन कलौ पुनन्ति ते कायेन वाचा मनसापि पातकम् नित्यम् प्रकुर्वन्ति शठाहठेन ये परस्वपुष्टा मलिना दुराशयाः सप्ताह यज्ञेन कलौ पुनन्ति ते अत्र ते कीर्तयिष्याम इतिहासम् पुरातनम् यस्य श्रवणमात्रेण पापहानिः प्रजायते तुङ्गभद्रातटे पूर्वम् अभूपत्तनमुत्तमम् यत्र वर्णा स्वधर्मेण सत्यसत्कर्म तत्पराः आत्मदेवः पुरे तस्मिन् सर्ववेदविशारदः श्रोतस्मार्तेषु निष्णातो द्वितीय इव भास्करः भिक्षुको वित्तवान् लोके तत्प्रिया धुन्धुली स्मृता स्ववाक्यस्थापिका नित्यम् सुन्दरी सुकुलोद्भवा लोकवार्तारता क्रूरा प्रायशो बहुजल्पिका शूरा च गृहकृत्येषु कृपणा कलह प्रिया एवम् निवसतौ प्रेम्णा दम्पत्यौ रममाणयोः अर्थाकामस्तयोरासन् न सुखाय गृहादिकम् पश्चाद्धर्मा समारब्धा ताभ्याम् सन्तानहेतवे गोभो हिरण्यवासांसे देनेभ्यो यच्छतः सदा धनार्धम् धर्ममार्गेण ताभ्याम् नीतम् तथापि च न पुत्रौ नापि वा पुत्रे ततश्चिन्तातुरो भृशम् एकदा सद्विजो दुःखात् गृहम् त्यक्त्वा वनम् गतः मध्याह्ने तिसृतौ जातः तडागम् समुपेयिवान् पीत्वा जलम् निषण्णस्तु प्रजा दुःखेन कर्षितः मुहूर्तादपि तत्रैव सन्न्यासे कश्चिदागतः दृष्ट्वा पीतज्जलम् तम् तु विप्रो यातस्तदन्तिकम् नत्वा च पादयोस्तस्य निःश्वसन संस्थितः पुरः यतिरुवाच कथम् रोदिश विप्रत्वम् का ते चिन्ता बलीयसि वद त्वम् सत्वरम् मह्यम् स्वस्य दुःखस्य कारणम् ब्रह्मण उवाच
किं ब्रवीमिरषे दुःखं पूर्व पापेन संचितं मदेया पूर्व जास्तोयं कवोष्णमुपभुञ्जते मद्दत्तं नैव गृह्णन्ते प्रीत्या देवा द्विजातयः प्रजा दुःखेन शून्योऽहं प्राणास्त्यक्तुमिहागतः धिग्जीवितं प्रजाहीनं धिग्गृहं च प्रजां विना धिग्धनं चानपत्यस्य धिक्कुलं सन्ततिं विना पाल्यते या मया धेनुः सा वन्ध्या सर्वथा भवेत् यो मया रोपितो वृक्षः सोऽपि वन्ध्यत्वमाश्रयेत् यत्फलं मद्गृहायातं तच्च शीघ्रं विनश्यते निर्भाग्यस्यानपत्यस्य किमतो जीविते न मे। इत्युक्त्वा चरुरोदोच्चै तत्पार्श्वं दुःखपीडितः तदा तस्य यतेश्चित्ते करुणाभुद्गरीयसे तदभालाक्षरमालां च वाचयामास योगवान् सर्वं ज्ञात्वा यते पश्चाद् विप्रमोचे सविस्तरं यतिरुवाच मुञ्चा ज्ञानं प्रजारूपं बलिष्ठा कर्मणो गतिः विवेकं तु समासाद्य त्यजत् संसारवासनं शृणु विप्रमयातेद्य प्रारब्धं तु विलोकितं सप्तजन्मावधित्तव पुत्रो नैव च नैव च संतते सगरो दुःखं अवापाङ्गः पुरा तथा रे मुञ्चाद्य कुटुम्बाशां संन्यासे सर्वथा सुखं। ब्राह्मण उवाच विवेकेन भवेत् किं मे पुत्रं देहि बलादपि नो चित्यजाम्यहं प्राणा त्वदग्रे शोकमूर्च्छितः पुत्रादिसुखहीनोऽयं संन्यासः शुष्क एव हि गृहस्थ सरसो लोके पुत्रपौत्र समन्वितः। इति विप्राग्रहं दृष्ट्वा प्राब्रवीत् स तपोधनः चित्रकेतुर्गतः कष्टं विदलेख विमार्जनात् न यास्यसि सुखं पुत्राद् यथा दैवहतोद्यमः। अतो हठेन युक्तोऽसि ह्यर्थिनं किं वदाम्यहम् तस्याग्रहं समालोक्य फलमेकं स दत्तवान् इदं भक्षय पत्न्या त्वं ततः पुत्रो भविष्यति सत्यं शौचं दयादानम् एकभक्तं तु भोजनं वर्षावधि स्त्रिया कार्यं तेन पुत्रोति निर्मलः। एवमुक्त्वा ययो योगे विप्रस्तु गृहमागतः पत्न्या पाणौ फलं दत्त्वा स्वयं यातस्तु कुत्रचित् तरुणे कुटिला तस्य सख्यग्रे चरुरोदः। अहो चिन्ता ममुत्पन्ना फलं चाहं न भक्षये फलभक्षेण गर्भ स्यात् गर्भेणोदरवृद्धिता स्वल्पभक्षं ततो शक्तिः गृहकार्यं कथं भवेत् दैवाद्धाटे व्रजेद् ग्रामे पलायेद् गर्भिणी कथं शुकवन्निवसेद् गर्भ तम कुक्षे कथमुत्सृजेत् तिर्यक्चेदागतो गर्भ तदा मे मरणं भवेत् प्रसूतौ दारुणं दुःखं सुकुमारे कथं सहे मन्दायां मयि सर्वस्वं नन्दान्दास्तंहरित्तदा सत्यशौचादिनियमो दुराराध्य सदृश्यते लालने पालने दुःखं प्रसूतायाश्च वर्तते वन्ध्या वा विधवा नारे सुखिनी चेति मे मतिः। एवं कुतर्क योगेन तत्फलं नैव भक्षितं पत्या पृष्टं फलं भुक्तं भुक्तं चेति तयेरितम्। एकदा भगिनी तस्या तद्गृहं स्वेच्छया गता तदग्रे कथितं सर्वं चिन्तेयं महते हि मे दुर्बलातेन दुःखेन यनुजै कर्वाणि किं सा ब्रवीन् मम गर्भोऽस्ते तम दास्यामि प्रसूतितः। तावत्कालं स गर्भेव
गुप्ता तिष्ठ गृहे सुखम् वित्तं त्वं मत्पतेर्यच्छ सते दास्यति बालकम् षाण्मासिको मृतो बाल इति लोको वदिष्यते तं बालं पोषयिष्यामि नित्यमागत्यते गृहे फलमपर्यधेन्वै त्वं परीक्षार्थं तु साम्प्रतं तत्तदाचरितं सर्वं तथैव स्त्री स्वभावतः अथ काले न सा नारे प्रसूता बालकं तदा आनीय जनको बालं रहस्ये धुन्दुलिं ददौ तया च कथितं भर्त्रे प्रसूतः सुखमर्भकः लोकस्य सुखमुत्पन्नम् आत्मदेव प्रजोदयात् ददौ दानं द्विजातिभ्यो जातकर्म विधाय च गीतवादित्र घोषोऽभूत् द्वारे मङ्गलं बहु भर्तुरग्रे ब्रवेद वाक्यं स्तन्यं नास्ति कुचे मम अन्यस्तन्येन निर्दुग्धा कथं पुष्णामि बालकं मत्स्वसुश्च प्रसूताया मृतो बालस्तु वर्तते तामाकार्य गृहे रक्ष सातिर्भं पोषयिष्यते पतिना तत्कृतं सर्वं पुत्र रक्षण हेतवे पुत्रस्य धुन्दुकारेते नाम मात्रा प्रतिष्ठितम् त्रिमासे निर्गते चाथ साधेनु सुशुविर्भकम् सर्वाङ्गसुन्दरम् दिव्यम् निर्मलम् कनकप्रभम् दृष्ट्वा प्रसन्नो विप्रस्तो संस्कारान् स्वयमादधे मत्वाश्चर्यम् जनाः सर्वे दिदृक्षार्थम् समागताः भाग्योदयोऽधुना जात आत्मदेवस्य पश्यत धेनवा बालः प्रसूतस्तु देवरूपेति कौतुकम् न ज्ञातम् तद्रहस्यम् तु केनापि विधियो गतः गोकर्णम् तम् सुतम् दृष्ट्वा गोकर्णम् नाम चाकरोत् कियत्काले न तो जातौ तरुणो तनया बुभौ गोकर्णः पण्डितो ज्ञानी धुन्धकारी महाखलः स्नानशौचक्रियाहीनो दुर्भक्षी क्रोधवर्धितः दुष्परिग्रहकर्ता च शवहस्तेन भोजनम् चौरः सर्वजनद्वेषे परवेश्मप्रदीपकः लालनायार्भकान् धृत्वा सद्यः कूपे न्यपातयत् हिंसकः शस्त्रधारी च दीनान्धानम् प्रपीडकः चाण्डालाभिरतो नित्यम् पाशहस्तश्वसङ्गतः तेन वैश्याकुसङ्गेन पित्र्यम् वित्तम् तु नाशितम् एकदा पितरौ ताड्य पात्राणि स्वयमाहरत् तत्पिता कृपण प्रोच्चै धनहीनोरुरोदः वन्ध्यत्वं तु समीचीनम् कुपुत्रो दुःखदायकः क्व तिष्ठामि क्व गच्छामि को मे दुःखम् व्यपोहयेत् प्राणास्त्यजामि दुःखेन हा कष्टम् मम संस्थितम् तदानीम् तु समागत्य गोकर्णो ज्ञानसंयुतः बोधयामास जनकम् वैराग्यम् परिदर्शयन् असार खलु संसारो दुःखरूपे विमोहकः सुतः कस्य धनम् कस्य स्नेहवाञ्ज्वलते निशम् न चेन्द्रस्य सुखम् किञ्चिन् न सुखम् चक्रवर्तिनः सुखमस्ति विरक्तस्य मुनेरेकान्तजीविनः मुञ्चा ज्ञानम् प्रजारूपम् मोहतो नरके गतिः निपतिष्यति दोहोऽयम् सर्वम् त्यक्त्वा वनम् व्रज तद्वाक्यम् तु समाकर्ण्य गन्तु कामः पिता ब्रवेत् किम् कर्तव्यम् वने तात तत्त्वम् वद सविस्तरम् अन्धकूपे स्नेहपाशे बद्धः पङ्गुरहम् शठः कर्मणा पतितो नूनम् मामुद्धर दयानिधे गोकर्ण उवाच देहेऽस्ति मांस रुधिरेऽभिमतिम् त्यज त्वम् जायासुतादिषु सदा ममताम् विमुञ्च पश्यानि सम् जगदिदम् क्षणभङ्गनिष्ठम्
वैराग्य राग रसिको भव भक्ति निष्ठः धर्म भजस्व सततम् त्यज लोक धर्मान् सेवस्व साधु पुरुषान् जहि काम तृष्णाम् अन्यस्य दोष गुण चिंतन माशु मुक्त्वा सेवा कथा रसमहो नितरं पिबत्वम् एवं सुतोक्ति वशतोपि गृहं विहाय यातो वनं स्थिरमतिर्गत षष्टि वर्षः युक्तो हरेरनुदिनं परिचर्ययासौ श्रीकृष्णमापनियतम् दशमस्य पाठात् इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवत माहात्म्ये विप्रमोक्षो नाम चतुर्थोऽध्यायः अथ पञ्चमोऽध्यायः धुन्धुकारी को प्रेत योनि की प्राप्ति और उससे उद्धार। सूत उवाच पितरयो परते तेन जननी ताडिता भृशम् क्व वित्तं तिष्ठति ब्रूहे हनिश्चेलत्तया न चेत् इति तद्वाक्य संत्रासात् जनन्या पुत्र दुःखतः कूपे पातः कृतो रात्रौ तेन सा निधनम् गता गोकर्णस्तीर्थयात्रार्थम् निर्गतो योग संस्थितः न दुःखम् न सुखम् तस्य न वैरेणापि बान्धवः धुन्धुकारे गृहे तिष्ठत् पञ्चपल्यवधूवृतः अत्युग्रकर्म कर्ता च तत्पोषण विमूढधेः एकदा कुलटास्तास्तु भूषणान्यभिलिप्सवः तदर्थम् निर्गतो गेहात् कामान्धो मृत्युमस्मरन् यतस्ततश्च संहृत्या वित्तम् वेश्म पुनर्गतः ताभ्यो यच्छत्सु वस्त्राणि भूषणानि कियन्ति च बहुवित्त च यम् दृष्ट्वा रात्रौ नार्यो व्यचारयन् चौर्यम् करोत्यसौ नित्यम् अतो राजा ग्रहिष्यते वित्तम् हृत्वा पुनश्चैनम् मारयिष्यति निश्चितम् अतोऽर्थगुप्त ये गूढम् अस्माभिः किम् न हन्यते निहत्यैनम् गृहीत्वार्थम् यास्यामो यत्र कुत्रचित् इति तानिश्चयम् कृत्वा सुप्तम् सम्बन्ध्य रश्मिभिः पाशमकण्ठे निधायास्य तन्मृत्युमुपचक्रमुः त्वरितम् न ममारासौ चिन्तायुक्तास्तदाभवन् तप्ताङ्गारसमूहांश्च तन्मुखे हि विचिक्षिपुः अग्निज्वालाति दुःखेन व्याकुलो निधनम् गतः तम् देहम् मुमुचुर्गते प्रायः साहसिकः स्त्रियः न ज्ञातम् तद्रहस्यम् तु केनापीदम् तथैव च लोके पृष्टा वदन्ति स्म दूरम् यातः प्रियो हिनः आगमिष्यति वर्षेऽस्मिन् वित्तलोभ विकर्षितः स्त्रीणाम् नैव तु विश्वासम् दुष्टानाम् कारहितबुधः विश्वासे यः स्थितौ मूढ स दुःखै परिभूयते सुधामयम् वचो यासाम् कामिनम् रसवर्धनम् हृदयम् चुरधाराभम् प्रियः को नाम योषिताम् संहृत्य वित्तम् तायाताः कुलटा बहुभर्तृकाः धुन्धकारे बभूवाथ महान् प्रेत कुकर्मतः वात्यारोपधरो नित्यम् धावन् दश दिशोऽन्तरम् शेतातप परिक्लिष्टौ निराहारः पिपासितः न लेभे शरणम् क्वापि हादय वेति मुहुर्वदन् कियत्कालेन गोकर्णो मृतम् लोकादबुध्यत अनाथम् तम् विदित्वैव गया श्राद्धमचेकरत् यस्मिंस्तीर्थे तु संयाते तत्र श्राद्धमवर्तयत् एवम् भ्रमन् स गोकर्णः स्वपुरम् समुपेयिवान् रात्रौ गृहाङ्गणे स्वप्तुम् आगतो लक्षितः परै तत्र सुप्तम् स विज्ञाय धुन्धुकारे स्वबान्धवम् निशीथे दर्शयामास महारुद्रतरम् वपुः सकृन्मेष सकृद्धस्ते
सकृच्च महिषो भवत् सकृदिन्द्र सकृच्चाग्निः पुनश्च पुरुषो भवत् वैपरीत्यमिदं दृष्ट्वा गोकर्णो धैर्यसंयुतः अयं दुर्गतिकः कोपे निश्चित्याथ तमब्रवीत्। गोकर्ण उवाच कस्त्वमुग्रतरो रात्रौ कुतो यातो दशामिमाम् किं वा प्रेता पिशाचो वा राक्षसोऽसीति शंसनः। सूत उवाच एवं पृष्टस्तदा तेन रुरोदोच्चै पुनः पुनः अशक्तो वचनोच्चारे संज्ञा मात्रं चकारः। ततोऽञ्जलो जलं कृत्वा गोकर्णस्तमुदैरयत् तत्सेकहत पापोऽसौ प्रवक्तुमुपचक्रमे। प्रेत उवाच अहं भ्राता त्वदीयोऽस्मि धुन्दुकारेति नामतः स्वकीयेनैव दोषेण ब्रह्मत्वं नाशितं मया कर्मणो नास्ति संख्या मे महाज्ञाने विवर्तिनः। लोकानां हिंसकः सोऽहं स्त्रीभिर्दुःखेन मारितः अतः प्रेतत्वमापन्नो दुर्दशां च वहाम्यहम्। वाताहारेण जीवामि दैवाधीनफलोदयात् अहो बन्धो कृपासिन्धो भ्रातर्मामाशुमोचय। गोकर्णो वचनं श्रुत्वा तस्मै वाक्यमथाब्रवीत्। गोकर्ण उवाच त्वदर्थं तु गयापिण्डो मया दत्तो विधानतः तत्कथं नैव मुक्तोऽसि ममाश्चर्यमिदं महत्। गया श्राद्धान्न मुक्तिश्चेत् उपायो न परस्पृह किं विधेयं मया प्रेत तत्त्वं वद सविस्तरम्। प्रेत उवाच गया श्राद्धशतेनापि मुक्तिर्मे न भविष्यते उपायमपरं कञ्चित् त्वं विचारय साम्प्रतम्। इति तद्वाक्यमाकर्ण्य गोकर्णो विस्मयं गतः। शतश्राद्धिर्न मुक्तिश्चेत् असाध्यं मोचनं तव इदानीं तु निजं स्थानम् अतिष्ठ प्रेतनिर्भयः। त्वन्मुक्तिसाधकं किञ्चित् आचरिष्ये विचार्य च धुन्धुकारे निजस्थानम् तेनादिष्टस्ततो गतः। गोकर्णाश्चिन्तयामास तां रात्रिं न तदध्यगात् प्रातस्तमागतं दृष्ट्वा लोका प्रीत्यासमागताः। तत्सर्वं कथितं तेन यज्जातं च यथा निशे विद्वांसो योगनिष्ठाश्च ज्ञानिनो ब्रह्मवादिनः। तन्मुक्तिं नैव ते पश्यन् पश्यन्तः शास्त्रसञ्चयान् ततः सर्वे सूर्यवाक्यं तन्मुक्तौ स्थापितं परम्। गोकर्णस्तम्बनं चक्रे सूर्यवेगस्य वै तदा तुभ्यं नमो जगत्साक्षिन् ब्रूहि मे मुक्तिहेतुकम्। तच्छ्रुत्वा दूरतः सूर्यः स्फुटमित्यभ्यभाषत श्रीमद्भागवतान्मुक्तिः सप्ताहं वाचनं कुरु। इति सूर्यवच सर्वै धर्मरूपं तु विश्रुतम् सर्वे ब्रुवन् प्रयत्नेन कर्तव्यं सुकरं त्विदं। गोकर्णो निश्चयं कृत्वा वाचनार्थं प्रवर्तितः तत्र संश्रवणार्थाय देशग्रामाज्जनाययोः पङ्ग्वन्दवृद्धमन्दाश्च तेऽपि पापक्षयाय वै समाजस्तु महान् जातो देवविस्मयकारकः। यदैवासनमास्थाय गोकर्णो कथयत् कथाम् सप्रेतोऽपि तदा यातः स्थानम् पश्यन्नितस्ततः। सप्तग्रन्थयुतम् तत्र पश्यत् केचकमुच्छ्रितम् तन्मूलच्छिद्रमाविश्य श्रवणार्थम् स्थितौ ह्यसौ वातरोऽपि स्थितिम् कर्तुम् अशक्तो वंशमाविशत्। वैष्णवं ब्राह्मणं मुख्यं श्रोतारं परिकल्प्य सः प्रथमस्कन्धतः स्पष्टं
आख्यानम धेनु जो करोत दिनांते रक्षिता गाथा गदा चित्रम बभूवः वंशैक ग्रंथ भेदो भूत सशब्दं पश्यतां सतां द्वितीयेन्हे तथा सायं द्वितीय ग्रंथ भेदनम तृतीयेन्हे तथा सायं तृतीय ग्रंथ भेदनम एवं सप्त दिनेश्चैव सप्त ग्रंथे विभेदनम कृत्वा सद्वादश स्कंध श्रवणात् प्रेतताम जहो दिव्य रूप धरो जातः तुलसी दाम मंडितः पेतवासा घनश्यामो मुकुटे कुंडलान्वितः न नाम भ्रातरम सद्यो गोकर्णमिति चाब्रवीत त्वयाहं मोचितो बंधो कृपया प्रेतकस्मलात् धन्या भागवती वार्ता प्रेत पीड़ा विनाशिनी सप्ताहोऽपि तथा धन्यः कृष्ण लोक फल प्रदः कंपन्ते सर्व पापाने सप्ताह श्रवणे स्थिते अस्माकं प्रलयं सद्यः कथा चेयं करिष्यते आर्द्रं शुष्कं लघुस्थूलं वाङ्मनः कर्मभिकृतं श्रवणं विदहेत् पापं पावक समिधो यथा अस्मिन् वै भारते वर्षे सूरिभिर्देव संसदे अकथा श्राविणं पुंसां निष्फलं जन्म कीर्तितम् किं मोहतो रक्षितेन सुपुष्टेन बलीयसा अध्रुवेण शरीरेण शुकशास्त्र कथां विना अस्थिस्तम्भं स्नायुबद्धं मांसशोणितलेपितं चरमावनद्धं दुर्गन्धं पात्रं मूत्रपुरेशयोः जराशोकविपाकार्तं रोगमन्दिरमातुरं दुष्पौरं दुर्धरं दुष्टं सदोषं क्षणभङ्गुरं कृमिविड्भस्मसंज्ञान्तं शरीरमिति वर्णितम् अस्थिरेण स्थिरं कर्म कुतो यम साधयेन्न हि यत् प्रातः संस्कृतं चान्न सायं तच्च विनश्यते तदेय रस संपुष्टे काये का नाम नित्यता सप्ताह श्रवणाल्लोके प्राप्यते निकटे हरिः अतो दोष निवृत्त्यर्थम् एतदेव हि साधनम् बुद्बुदा इव तो येषु मशका इव जन्तुषु जायन्ते मरणायैव कथा श्रवणवर्जिताः जडस्य शुष्कवंशस्य यत्र ग्रंथ विभेदनम् चित्रम् किमु तदा चित्त ग्रंथ भेद कथा श्रवात् भिद्यते हृदय ग्रंथे छिद्यन्ते सर्व संशयाः क्षीयन्ते चास्य कर्माणि सप्ताह श्रवणे कृते संसार कर्दमालेप प्रक्षालन पटीयसे कथा तीर्थे स्थिते चित्ते मुक्तिरेव बुधे स्मृता एवं ब्रवति वै तस्मिन् विमानमागमत्तदा वैकुण्ठवासिभिर्युक्तं प्रस्फुरदीप्तिमण्डलम् सर्वेषां पश्यतां भेजे विमानं धुन्दुलीसुतः विमाने वैष्णवान् वीक्ष्य गोकर्णो वाक्यमब्रवीत् गोकर्ण उवाच अत्रैव बहव सन्ति श्रोतारो मम निर्मलाः आनीतानि विमानानि न तेषां युगपत्कुतः श्रवणं समभागेन सर्वेषामिह दृश्यते फलभेदः कुतो जातः प्रब्रुवन्तु हरिप्रियाः हरिदासा ऊचुः श्रवणस्य विभेदेन फलभेदोऽत्र संस्थितः श्रवणं तु कृतं सर्वै न तथा मननं कृतम् फलभेदस्ततो जातो भजनादपि मानद सप्तरात्रमुपोष्यैव प्रेतेन श्रवणं कृतम् मननादि तथा तेन स्थिरचित्ते कृतं भृशम् अदृढं च हतं ज्ञानं प्रमादेन हतं श्रुतं सन्दिग्धो हि हतो मन्त्रो व्यग्रचित्तो हतो जपः अवैष्णवो हतो देशो हतं श्राद्धमपात्रकम्
हतम श्रोत्र ये दानम अनाचारम हतम कुलम विश्वासो गुरुवाक्येषु स्वस्मिन् दीनत्व भावना मनो दोषजयश्चैव कथायां निश्चला मतिः एवमाधिकृतं चेत् स्यात् तदा वैश्रवणे फलम् पुनः श्रवान्ते सर्वेषां वैकुण्ठे वसति ध्रुवम् गोकर्ण तव गोविन्दौ गोलोकम् दास्यति स्वयम् एवमुक्त्वा ययौ सर्वे वैकुण्ठम् हरिकीर्तनाः श्रावणे मासे गोकर्णः कथा मूचे तथा पुनः कथा समाप्तो यज्जातम् श्रूयताम् तच्च नारद विमानैः सह भक्तैश्च हरिराविर्बभूवः जय शब्दा नमः शब्दा तत्रासन् बहवस्तदा पाञ्चजन्यध्वनिम् चक्रे हर्षात् तत्र स्वयम् हरिः गोकर्णम् तु समालिङ्ग्यात् करोत् स्वसदृशम् हरिः श्रोत्रिनन्यान् घनस्यामान् पीतकोशेयवाससः किरेटिना कुण्डलिना तथा चक्रे हरिक्षणात् तद्ग्रामे ये स्थिता जैव आश्वचाण्डालजातयः विमाने स्थापितास्तेऽपि गोकर्ण कृपया तदा प्रेषिता हरिलोके ते यत्र गच्छन्ति योगिनः गोकर्णेन स गोपालो गोलोकम् गोपवल्लभम् कथाश्रवणतः प्रेतो निर्ययो भक्तवत्सलः अयोध्यावासिनः पूर्वम् यथा रामेण सङ्गताः तथा कृष्णेन ते नीता गोलोकम् योगि दुर्लभम् यत्र सूर्यस्य सोमस्य सिद्धानाम् न गतिः कदा तम् लोकम् हि गतास्ते तु श्रीमद्भागवतस्रवात् ब्रूमोत्र ते किम् फलवृन्दमुज्ज्वलम् सप्ताहयज्ञेन कथासु सञ्चितम् कर्णेन गोकर्णकटाक्षरो ये पीतश्च ते गर्भगता न भूयः वाताम्बुपर्णाशन देह शोषणे तपोभिरुग्रैश्चिरकाल सञ्चितैः योगैश्च संयान्ति न ताम् गतिम् वै सप्ताह गाथा श्रवणेन यान्तियाम् इतिहासमिमम् पुण्यम् शाण्डिल्योऽपि मुनीश्वरः पठते चित्रकूटस्थो ब्रह्मानन्द परिप्लुतः आख्यानमेतत् परमम् पवित्रम् श्रुतम् सकृद्वै विदहे दगौघम् श्राद्धे प्रयुक्तम् पितृतृप्तिमाहवे नित्यम् सुपाठाद पुनर्भवम् च इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये गोकर्णमोक्षवर्णनम् नाम प्रथमोऽध्यायः अथ षष्ठोऽध्यायः सप्ताहयज्ञ की विधि कुमारा ओचुः अथ ते सम्प्रवक्ष्यामः सप्ताह श्रवणे विधिम् सहायैर्वसुभिश्चैव प्रायः साध्यो विधिस्मृतः दैवज्ञम् तु समाहूय मुहूर्तम् पृच्छयत्नतः विवाहे यादृशम् वित्तम् तादृशम् परिकल्पयेत् नभस्य अश्विनोर्जौ च मार्गशीर्षः सुचिर्नभाः एते मासाः कथारम्भे श्रोत्रिणाम् मोक्षसूचकाः मासानाम् विप्रहेयानि तानि त्याज्यानि सर्वथा सहायाश्चेतरे तत्र कर्तव्यासोद्यमाश्च ये देशे देशे तथा सेयम् वार्ता प्रेष्या प्रयत्नतः भविष्यति कथा चात्र आगन्तव्यम् कुटुम्बिभिः दूरे हरिकथा केचित् हरे चाच्युतकीर्तनाः स्त्रिया शूद्रादयो ये च तेषाम् बोधो यतो भवेत् देशे देशे विरक्ता ये वैष्णवा कीर्तनोत्सुकाः तेष्वेव पत्रम् प्रेष्यम् च तल्लेखनमितीरितम् सताम् समाजो भविता सप्तरात्रम् सुदुर्लभः अपूर्वरसरूपैव
कथा चात्र भविष्यते श्री भागवत पीयूष पानाय रसलंपटाः भवन्तश्च तथा शीघ्रम् आयात प्रेम तत्पराः नावकाशः कदाचिच्चेत् दिनं मात्रं तथापितो सर्वथा गमनं कार्यं क्षणोत्रैव सुदुर्लभः एवमाकारणं तेषां कर्तव्यं विनयेन च आगन्तुकानां सर्वेषां वासस्थानानि कल्पयेत् तीर्थे वापि वने वापि गृहे वा श्रवणं मतं विशाला वसुधा यत्र कर्तव्यं तत्कथास्थलम् शोधनं मार्जनं भूमे लेपनं धातुमण्डनं गृहोपस्करमुद्धृत्य गृहकोणे निवेशयेत् अर्वाक्पञ्चाहतो यत्नात् आस्तीर्णानि प्रमेलयेत् कर्तव्यो मण्डपः प्रोच्चये कदलीखण्डमण्डितः फलपुष्पदलैर्विश्व वितानेन विराजितः चतुर्दिक्षुध्वजारोपो बहुसम्पद्विराजितः ऊर्ध्वं सप्तैव लोकाश्च कल्पनीया सविस्तरम् तेषु विप्राविरक्ताश्च स्थापनीया प्रबुद्ध्य च पूर्वं तेषामासनानि कर्तव्यानि यथोत्तरम् वक्तुश्चापि तदा दिव्यम् आसनम् परिकल्पयेत् उदङ्मुखो भवेद्वक्ता श्रोता वै प्राङ्मुखस्तदा प्राङ्मुखश्चिद् भवेद्वक्ता श्रोता चोदमुखस्तदा अथवा पूर्वदिग्गेया पूज्य पूजक मध्यतः श्रोत्रेणां मागमे प्रोक्ता देशकालादिको विदैः विरक्तो वैष्णवो विप्रो वेदशास्त्र विशुद्धिकृत् दृष्टान्तकुशलो धीरो वक्ता कायोति निःस्पृहः अनेक धर्म विभ्रान्ताः स्त्रैणा पाखण्डवादिनः शुकशास्त्र कथोच्चारे त्याज्यास्ते यदि पण्डिताः वक्तु पार्श्वे सहायार्थम् अन्यः स्थाप्यस्त्यथाविदः पण्डितः संशयिच्छेता लोकबोधन तत्परः वक्त्राक्षौरम् प्रकर्तव्यम् दिनादर्वाग्व्रताप्तये अरुणोदये सो निवर्त्य शौचम् स्नानम् समाचरेत् नित्यम् सङ्क्षेपतः कृत्वा सन्ध्याद्यम् स्वम् प्रयत्नतः कथा विघ्न विघाताय गणनाथम् प्रपूजयेत् पितृन् सन्तर्प शुद्ध्यर्थम् प्रायश्चित्तम् समाचरेत् मण्डलम् च प्रकर्तव्यम् तत्र स्थाप्यो हरिस्तथा कृष्णमुद्दिश्य मन्त्रेण चरित पूजाविधिम् क्रमात् प्रदक्षिण नमस्कारान् पूजान्ते स्तुतिमाचरेत् संसार सागरे मग्नम् दीनम् माम् करुणानिधे कर्म मोह गृहीताङ्गम् मामुद्धर्भवर्णवात् श्रीमद्भागवतस्यापि ततः पूजा प्रयत्नतः कर्तव्या विधिना प्रीत्या धूपदीपसमन्विता ततस्तु श्रीफलम् धृत्वा नमस्कारम् समाचरेत् स्तुतिः प्रसन्नचित्तेन कर्तव्या केवलम् तदा श्रीमद्भागवताख्योऽयम् प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थम् भव सागरे मनोरथो मदीयोऽयम् सफलः सर्वथा त्वया निर्विघ्नेनैव कर्तव्यो दासोऽहम् तव केशवः एवम् दीनवचः प्रोच्य वक्तारम् चाथ पूजयेत् सम्भूष्य वस्त्रभूषाभि पूजान्ते तम् च संस्तवेत् शुकरूप प्रबोधज्ञ सर्वशास्त्र विशारद एतत् कथा प्रकाशेन मदज्ञानम् विनाशय तदग्रे नियम पश्चात् कर्तव्य श्रेयसे मुदा सप्तरात्रम् यथाशक्त्या धारणीयस्त एव हि वर्णम् पञ्च विप्राणाम् कथाभङ्गनिवृत्तये कर्तव्यम् तिर्हरिर्जाप्यम् द्वादशाक्षर विद्यया
ब्राह्मणान् वैष्णवाश्चान्यान् तथा कीर्तनकारिणः नत्वा सम्पूज्य दत्ताज्ञः स्वयमासनमाविशेत् लोकवित्तधनागार पुत्रचिन्ताव्युदस्य च कथाचित्त शुद्धमतिः सलभेत् फलमुत्तमम् आसूर्योदयमारभ्य सार्धत्रिप्रहरान्तकम् वाचनीया कथा सम्यक् धीरकण्ठम् सुधीमता कथाविरामकर्तव्यो मध्याह्ने घटिकाद्वयम् तत्कथामनुकार्यम् वै कीर्तनम् वैष्णवे तदा मलमूत्रजयार्थम् हि लघ्वाहारः सुखावहः हविष्यान्ने न कर्तव्यो ह्येकवारम् कथार्थिना उपोष्य सप्तरात्रम् वै शक्तिश्चेच्छृणुयात् तदा घृतपानम् पयः पानम् कृत्वा वै शृणुयात् सुखम् फलाहारेण वा भाव्यम् एकभुक्तेन वा पुनः सुखसाध्यम् भवेद्यत् कर्तव्यम् श्रवणाय तत् भोजनम् तु वरम् मन्ये कथाश्रवणकारकम् नोपवासो वरः प्रोक्तः कथा विघ्नकरो यदि सप्ताहव्रतिनाम् पुंसाम् नियमाच्छृणु नारद विष्णुदीक्षाविहीनानाम् नाधिकारः कथाश्रवे ब्रह्मचर्यमदसुप्तिः पत्रावल्याम् च भोजनम् कथा समाप्तो भुक्तिम् च कुर्यान्नित्यम् कथाव्रते द्विदलम् मधुतैलम् च गरिष्ठान्नम् तथैव च भावदुष्टम् पर्युषितम् जह्यान्नित्यम् कथाव्रते कामम् क्रोधम् मदम् मानम् मत्सरम् लोभमेव च दम्भम् मोहम् तथा द्वेषम् दूरयेच्च कथाव्रते वेदवैष्णवविप्राणाम् गुरुगोव्रतिनाम् तथा स्त्रीराजमहताम् निन्दाम् वर्जयेद्य कथाव्रते रजस्वलन्त्यजमलेच्छ पतितव्रात्यकैस्तथा द्विजवेदबाह्यैश्च नवदिद्य कथाव्रते सत्यम् शौचम् दयाम् मौनम् आर्जवम् विनयम् तथा उदारमानसम् तद्वत् एवम् कुर्यात् कथाव्रते दरिद्रश्च क्षयी रोगी निर्भाग्यपापकर्मवान् अनपत्य मोक्षकामः शृणुयाच्च कथामिमाम् अपुष्पाकाकवन्ध्या च वन्ध्याया च मृतार्भका त्रवद्गर्भ्या च या नारे तया श्राव्या प्रयत्नतः एतेषु विदिना श्रावे तदक्षयतरम् भवेत् अत्युत्तमा कथा दिव्या कोटियज्ञफलप्रदा एवम् कृत्वा व्रतविधे उद्यापनमथाचरेत् जन्माष्टमे व्रतमिव कर्तव्यम् फलकाङ्क्षिभिः अकिञ्चनेषु भक्तेषु प्रायो नोद्यापनाग्रहः श्रवणेनैव पूतास्ते निष्कामा वैष्णवा यतः एवम् न गाह यज्ञेऽस्मिन् समाप्ते श्रोतृभिस्तदा पुस्तकस्य च वक्तुश्च पूजा कार्यातिभक्तितः प्रसाद तुलसी माला श्रोतृभ्यश्चाथ दीयताम् मृदङ्गता ललितम् कर्तव्यम् कीर्तनम् ततः जय शब्दम् नमः शब्दम् शङ्ख शब्दम् च कारयेत् विप्रेभ्यो याचकेभ्यश्च वित्तमन्नम् च दीयताम् विरक्तश्चेद् भवेत् श्रोता गीता वाच्या परेहने गृहस्थश्चेत्तदा होमः कर्तव्यः कर्म शान्तये प्रतिश्लोकम् तु जुहुयात् विधिना दशमस्य च पायसम् मधुसर्पिश्च तिलान्नादिकसंयुतम् अथवा हवनम् कुर्यात् गायत्र्या सुसमाहितः तन्मयत्वात् पुराणस्य परमस्य च तत्त्वतः होमाशक्तौ बुधो होम्यम् दद्या तत्फलसिद्धये नानाच्छिद्रनिरोधार्थम् न्यूनताधिकतानयोः दोषयो प्रशमार्थम् च पठेन्नाम सहस्रकम् तेन स्यात् सफलम् सर्वम् नास्त्यस्मादधिकम् यतः द्वादश ब्राह्मणान् पश्चात्
भोजयेन मधुपायसैः दद्यात् सुवर्णम् धेनुम् च व्रतपूर्णत्वहेतवे शक्तौ फलत्रयमितम् स्वर्णसिंहम् विधाय च तत्रास्य पुस्तकम् स्थाप्य लिखितम् ललिताक्षरम् सम्पूज्यावाहनाद्यैस्तत् उपचारैः स दक्षिणम् वस्त्रभूषणगन्धाद्यै पूजिताय यतात्मने आचार्याय सुधीर्दत्त्वा मुक्तः स्याद्भवबन्धने एवम् कृते विधाने च सर्वपापनिवारणे फलदम् स्यात्पुराणम् तु श्रीमद्भागवतम् शुभम् धर्मकामार्थमोक्षाणाम् साधनम् स्यान्न संशयः कुमारा ऊचुः इति ते कथितम् सर्वम् किम् भूय श्रोतुमिच्छसि श्रीमद्भागवते नैव भुक्तिमुक्तिकरे स्थिते सूत उवाच इत्युक्त्वा ते महात्मानः प्रोचुर भागवतीम् कथाम् सर्वपापहराम् पुण्याम् भुक्तिमुक्तिप्रदायिनीम् शृण्वताम् सर्वभूतानाम् सप्ताहम् नियतात्मनाम् यथा विदितो देवम् तुष्टुभो पुरुषोत्तमम् तदन्ते ज्ञानवैराग्य भक्तीनाम् पुष्टता परा तारुण्यम् परमम् चाभूत् सर्वभूतमनोहरम् नारदश्च कृतार्थोऽभूत् सिद्धे स्वीये मनोरथे पुलके कृत सर्वाङ्गः परमानन्दसम्भृतः एवम् कथम् समाकर्ण्य नारदो भगवत्प्रियः प्रेम गद्गदया वाच तानुवाच कृताञ्जलिः नारद उवाच धन्योऽस्म्यन्युगृहीतोऽस्मि भवद्भिः करुणापरैः अद्य मे भगवान् लब्धः सर्वपापहरो हरिः श्रवणम् सर्वधर्मेभ्यो वरम् मन्ये तपोधनाः वैकुण्ठस्थो यतः कृष्णः श्रवणाद्यस्य लभ्यते सूत उवाच एवम् ब्रुवति वै तत्र नारदे वैष्णवोत्तमे परिभ्रमन् समायातः शुको योगेश्वरस्तदा तत्राययौ षोडशवार्षिकस्तदा व्यासात्मजो ज्ञान महाद्विचन्द्रमाः कथावसाने निजलाभपूर्णः प्रेम्णा पठन् भागवतम् शनैः शनैः दृष्ट्वा सदस्या परमोरुतेजसम् सद्य समुत्थाय ददुर्महासनम् प्रीत्या सुरर्षिस्तमपूजयत्सुखम् स्थितो वदत् संशृणुतामलाम् गिरम् श्रीशुक उवाच निगमकल्पतरुर्गलितम् फलम् शुकमुखादमृतद्रवसंयुतम् पिबत भागवतम् रसमालयम् मुहुरहो रसिका भुवि भावुकाः धर्म प्रोज्झित कैत्रवक्त्र परमो निर्मत्सराणाम् सदाम् वेद्यम् वास्तवमत्र वस्तु शिवदम् तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किम् वा परेरीश्वर सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तस्तणात् श्रीमद्भागवतम् पुराणतिलकम् यद्वैष्णवानाम् धनम् यस्मिन् पारमहंस्यमेव ममलम् ज्ञानम् परम् गीयते यत्र ज्ञानविरागभक्तिसहितम् नैष्कर्म्यमाविष्कृतम् तच्छृण्वन् प्रपटन् विचारणपरो भक्त्या विमुच्येन्नरः स्वर्गे सत्ये च कैलासे वैकुण्ठे नास्त्ययम् रसः अतः पिबन्तु सद्भाग्या मामा मुञ्चत कर्हिचित् सूत उवाच एवम् ब्रुवाणे सति बादरायणौ मध्ये सभायाम् हरिराविरासेत् प्रह्लादबल्युद्धव फाल्गुनादिभिः वृत्तसुरर्षिस्तमपूजयच्च तान् दृष्ट्वा प्रसन्नम् महदासने हरिम् ते चक्रिरे कीर्तनमग्रतस्तदा भवो भवान्या कमलासनस्तु तत्रागमत्कीर्तनदर्शनाय प्रह्लादस्तालधारे तरलगतितया चोद्धव कांस्यधारे वीणाधारे सुरर्षिस्वरकुशलतया रागकर्तार्जुनोऽभूत्
इंद्रौ वादिन मृदंगम जय जय सुकरा कीर्तने ते कुमारा यत्राग्रे भाववक्ता सरसरचनया व्यासपुत्रो बभूव ननर्त मध्ये त्रिकमेव तत्र भक्त्यादिकानां नटवत्सु तेजसाम् अलौकिकं कीर्तनमेतदीक्ष्य हरे प्रसन्नोऽपि वचो ब्रवीत्तत मत्तो वरं भाववृताद्रणुध्वं प्रीता कथा कीर्तनतोऽस्मि साम्प्रतम् श्रुत्वेति तद्वाक्यमते प्रसन्नाः प्रेमार्द्रचित्रा हरिमुच्चिरेते नगाह गाथा सुच सर्वभक्तै रेभे स्वया भाव्यमिति प्रयत्नात् मनोरथोऽयं परिपूरणीय तथेति चोक्त्वान्तरधीयताच्युतः ततो नमत्तच्चरणेषु नारद तथा शुकादेन पितापसांश्च अथ प्ररिष्टा परिनष्टमोहाः सर्वे ययोपेत्त कथामृतास्ते भक्ते सुताभ्यां सह रक्षिता सा शास्त्रे स्वकीये तदाशुकेन अतो हरिर्भागवतस्य सेवना चित्तं समायाति हि वैष्णवानां दारिद्र्यदुःखज्वरदाहितानां मायापिशाचे परिमर्दितानां संसारसिन्धौ परिपातितानां क्षेमाय वै भागवतं प्रगर्जते शौनक उवाच शुके नोक्तं कदा राज्ञे गोकर्णे न कदा पुनः सुरर्षये कदा ब्राह्म्ये छिन्दि मे संशयं त्विमम् सूत उवाच आकृष्ण निर्गमात्रिंशत् वर्षाधिकगते कलौ नवमेतौ नभस्ये च कथारम्भं शुकौ करोत् परेक्षिच्छ्रवणान्ते च कलौ वर्षशतद्वये शुद्धे शुचौ नवम्यां च धेनुजौ कथयत्कथाम् तस्मादपि कलौ प्राप्ते त्रिंशत् वर्षगते सति ओचुरुर्जे सिते पक्षे नवम्यां ब्रह्मणस्तुताः इत्येतत्ते समाख्यातम् यत् पृष्टोऽहं त्वया नघ कलौ भागवती वार्ता भवरोगविनाशिनी कृष्णप्रियं सकलकल्मषनाशनं च मुक्त्येकहेतुमिह भक्तिविलासकारे सन्तः कथानकमिदं पिबतादरेण लोके हि तीर्थपरिशीलनसेवया किम् स्वपुरुषमपि वीक्ष्य पाशहस्तं वदति यमः किल तस्य कर्णमूले परिहर भगवत्कथासु मत्तान् प्रभुरहमन्यनृणां न वैष्णवानाम् असारे संसारे विषय विषसङ्गा कुलधिया क्षणार्धं क्षेमार्धं पिबत शुकगाथा तुलसुधाम् किमर्थं व्यर्थं भो व्रजत कुपते कुत्सित कथे परेक्षित् साक्षेयच्छ्रवणगत मुक्त्युक्ति कथने रस प्रवाह संस्थे न श्री सुके नेरिता कथा कण्ठे सम्बध्यते येन स वैकुण्ठ प्रभुर्भवेत् इति च परमगुह्यम् सर्वसिद्धान्तसिद्धम् सपदि निगदितम् ते शास्त्रपुञ्जम् विलोक्य जगति सुखकथातो निर्मलम् नास्ति किञ्चित् पिब परसुखहेतोर्द्वादश स्कन्धसारम् एताम् यो नियततया शृणोति भक्त्या यश्चैनाम् कथयति शुद्ध वैष्णवाग्रे तौ सम्यग् विधिकरणात् फलम् लभेते यथार्थ्यान्न हि भुवे किमप्यसाध्यम् इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवत माहात्म्ये श्रवणविधिकथनम् नाम षष्ठोऽध्यायः ॐ तत्सत् श्रीगणेशाय नमः श्रीमद्भागवत महापुराणम् प्रारभ्यते प्रथमः स्कन्धः अथ प्रथमोऽध्यायः श्री सूत जी से शौनकादि ऋषियों का प्रश्न। जन्माद्यस्य यतो नवयादितरत चार्थेष्वभिज्ञस्वराट तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारि मृदं यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्म प्रोज्झित कैतवोत्र परमो निर्मत्सराणां सताम् विद्यम् वास्तवमत्र वस्तु शिवदम् तापत्रयोन्मूलनम्
श्रीमद्भागवते महामुनि कृते किं वा परेरीश्वरः सद्यो हृद्यवरुध्यते त्रकृतिभिः शुश्रूषुभिस्तच्छणात् निगमकल्पतरुर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः निमिषे निमिषक्षेत्रे ऋषयशौनकादयः सत्रं स्वर्गाय लोकाय सहस्रसममासता